నిలబడతారా కొంచెంసేపు స్ట్రైట్గా ఉండట్లా వచ్చేయండి బయటికేనా అదే కదా नारायण परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविं समुद्रे नितं विश्वशम्भवम् पद्मकोशप्रदेकाशं हृदयं चाप्यतोमुखम् अधो निश्यामि तस्यान्तेनाप्यापरितिष्ठति ज्वालमालाकुलं भाते विश्वस्यायतनं महत् वन्दलकुं शिलाभिस्तुलं पद्याघोषसन्निभम् तस्यान्ते सुजनं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महारगे विश्वाक्षरविश्वतोमुखः ओग्रभुग्रिभजन्तिस्तन्नाहारमजरकविः धिर्यपूर्वमदस्यायेरस्मयस्तस्य सन्ततः सन्तापयति स्वं देहः ओम श्री विष्णुवे नमः ओम विष्णुवे नमः ओम वषट्काराय नमः ओम देवदेवाय नमः ओम शाकपे नमः ओम दिनवन्द्रे नमः ओम आदिदेवाय नमः ओम आदिदेवस्ताय नमः पुंडरीकाक्षाय नमः प्राणान्ते नमः ओम हरिप्रियाय नमः ओम स्वामे नमः वैकुण्ठाय नमः ओम चितोमुखाय नमः ऋषिकेशाय नमः ओम प्रमेयाय नमः आस्ते नमः वराहाय नमः ओम धर्मेधराय नमः ओम धर्मेशाय नमः ओम धर्मधुम्राय नमः पुरुषाय नमः सहस्राक्षाय नमः सहस्रपादाय नमः सर्वाय नमः सर्वदेयं ओम शरण्याय नमः ओम साधुवल्लभाय नमः ओम कौशलनन्दनाय नमः ओम श्रीमते नमः ओम कृष्णाष्टाय नमः ओम जगत्कर्तें ओम जगज्जयत्रें ओम जनार्दनाय नमः ओम जानकी वल्लभाय नमः ओम जय रूपाय नमः ओम जय श्याम ओम श्रीराधय वल्लभाय नमः शेषाय नमः ओम जगत्कर्तें ओम Sam Govinda, Sri Lakshmi Janake Sam Govinda, Sri Lakshmi Janake Sam Govinda, Sri Lakshmi Janake Sam Govinda, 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 गोविंदा शंकमर्दन गोविंदा गोविंदा हरि गोविंदा स्वामी अन्ना फुलार
साधनानदने अमे ఉండు ఉండు స్వామి నిలబడా Aja.